श्रीलक्ष्मीनारायणस्तोत्रम् चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मम् दोर्भिर्बिभ्रतसुरुचिरतनुं मेघविद्युन्निभाभम् गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तम् शङ्खचक्रगदापद्म कुम्भादर्शाब्जपुस्तकम् बिभ्रतं मेघचपल वर्णं लक्ष्मीहरिं भजे विद्युतप्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोको भवस्थे मलयेश्वराभ्यां शोको रुदीन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत् सुखानन्दविधायकाभ्यां भक्तावनाना रतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्या दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःख स्थितिदारिकाभ्यां दययैव दूरी कृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्ताव्रजाघौ घविदारकाभ्यां स्वीयाशयोद्भूतरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुर्धराभ्यां पद्मारिशङ्खा जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् अङ्घ्रिद्वयाभ्यश्चकल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं श्रीप्रदोषपूजास्तोत्रम् ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा
भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर्बिल्वाद्यः कुसुमेश्च चन्दनवरः सम्पूज्य जातोत्सवाः तत्पूजा विरताः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्रह्माण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुरवीर्यतापोद्भवम् पापिष्ठातिवरिष्ठमयकपकुल स्त्रियो निगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलये प्रदोष समये यः शङ्करानार्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभैः ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविरविद वाद्यव्युच्चयः सन्ततम् तदपादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरेर्हर शङ्कर स्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनेः बिल्वैरप्यमलेरमन्दविलसद्गन्धैर्मन्दान्वितेः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दीपपायनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूप सुसुधा पुरादिदारस्वादन व्यासक्ता शिवलिङ्गपूजन महोत्साहस्य सायं मुहुः वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना
नंदापार तरंग संगततनुर्भूति प्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्यमाम् रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चन सायं सन्ततमेव शान्तहृदयः सायं वदो संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्ञाज्जान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायंकालशिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भे पाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते संसारार्णवमज्जनेरनुदिनं तिष्ठन्ति बम्बारवेः लोकेशाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमस्कृत सत्सङ्गतेस्तत्फलम् सायास्यास्ति स एव भाग्यनिवः भारः सुराराधितः तदपादाम्बुजपूजनेन भगवन् भालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम् किं तः सायमुमा सहायचरणा भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं भूर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तदवन्नान्य विशेष कारणीयमे माचारः सतुष्यत्यपि तस्मात् स्यायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रतसुरुचिरतनुं मेघविद्युन्निभाभं गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तम् शङ्खचक्रगदापद्म कुम्भादर्शाब्जपुस्तकम् बिभ्रतं मेघचपल वर्णं लक्ष्मीहरिं भजे विद्युतप्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोको भवस्थे मलयेश्वराभ्यां शोको रुदीन स्थितिनाशकाभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां संपत् सुखानंद विधायकाभ्यां भक्तावनाना रतदीक्षिताभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च
विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्या दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःख स्थितिदारिकाभ्यां दययैव दूरी कृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघो घविदारकाभ्यां स्वीयाशयोद्भू तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुर्धराभ्यां पदमारिशङ्खा जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् अङ्घ्रिद्वयाभ्यश्चकल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतं। श्रीप्रदोषपूजास्तोत्रम् ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रां देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर्बिल्वाद्यः कुसुमेश्च चन्दनवरः सम्पूज्य जातोत्सवाः तत्पूजा विरतः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्रह्माण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुरवीर्यतापोद्भवम् पापिष्ठातिवरिष्ठमयकपकुल स्त्रियो निगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधन साधनादिविमुखो
भूभाररूपः परम् तद्वंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलये प्रदोष समये यः शङ्करानार्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविरविद वाद्यव्युच्चयः सन्ततम् तदपादाब्जरजः परम शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरेर्हर शङ्कर स्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनेः बिल्वैरप्यमलेरमन्दविलसद्गन्धैर्मन्दान्वितेः कुन्दैरर्चयति प्रकृष्टविभवैः कर्पूरदीपादिभिः सत्सङ्गे दीपपायनं भवतु मे यः सायमीशार्चनं ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्ष्यभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादिदारस्वादन व्यासक्ता शिवलिङ्गपूजन महोत्साहस्य सायं मुहुः वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्य मां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चन सायं सन्ततमेव शान्तहृदयः सायं वदो संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्जान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भे पाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते संसारार्णवमज्जनेरनुदिनं तिष्ठन्ति बम्बारवेः लोकेशाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमस्कृत सत्सङ्गतेस्तत्फलम् सायास्यास्ति स एव भाग्यनिवः धारः सुराराधितः तदपादाम्बुजपूजनेन भगवन् फालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम् किं तः सायमुमा सहाय चरणा भोजार्चनं चेद्भवेत् पातिव्रत्य
दैत्यसमं खलु व्रतमिदं त्यागेस्य किं भूर्भगो न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तद्वन्नान्य विशेषकारणीयमे माचारः सतुष्यत्यपि तस्मात्स्यायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रतसुरुचिरतनुं मेघविद्युन्निभाभम् गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्म कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपल वर्णं लक्ष्मीहरिं भजे विद्युतप्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोको भवस्थे मलयेश्वराभ्यां शोको रुदीन स्थितिनाशकाभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां सम्पत् सुखानन्द विधायकाभ्यां भक्तावनाना रतदीक्षिताभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्या दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःख स्थितिदारिकाभ्यां दययैव दूरी कृतदुर्गतिभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्ताव्रजाघो घविदारकाभ्यां स्वीयाशयोद्भू तरजस्तमोभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुर्धराभ्यां पदमारिशङ्खा जगदाधराभ्यां नित्यं युवाभ्यां नतिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् अङ्घ्रिद्वयाभ्यर्चककल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां
नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत् स्तोत्रं लक्ष्मी नारायणाष्टकम् एहि कामुस्मिक सुखं भुक्त्वा स लभते मृतम्। श्री प्रदोष पूजा स्तोत्रम् ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोष समये शिव पूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पंचाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्कर पदाम्बुज पूजनं च कृत्वा प्रदोष समयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूति पवित्र गात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर्बिल्वाद्यः कुसुमेश्च चन्दनवरः सम्पूज्य जातोत्सवाः तत्पूजा विरताः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्रह्माण्यमासाद्य च त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुरवीर्यतापोद्भवम् पापिष्ठातिवरिष्ठमयकपकुल स्त्रियो निगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधन साधनादिविमुखो भूभाररूपः परम् तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलये प्रदोष समये यः शङ्करानार्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभैः ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृते सते च जननी तत्सोदरो ब्राह्मणः तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविरविद वाद्यव्युच्चयः सन्ततम् तदपादाब्जरजः परम शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरेर्हर शङ्कर स्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनेः बिल्वैरप्यमलेरमन्दविलसद्गन्धैर्मन्दान्वितेः कुन्दैरर्चयति प्रकृष्टविभवः कर्पूरदीपादिभिः
सत्संगे दीपपायनं भवतु मे यः सायमीशार्चनम् ध्यात्वानंद घनो विभूति कवचो रुद्राक्ष भूषोत्सवः जिह्वा शंकर नाम रूप सुसुधा पुरादिदार स्वादन व्यासक्ता शिवलिंग पूजन महोत्साहस्य सायं मुहुः वासः स्यान्मम तस्य मंदिरवरे यः सायमीशार्चना नंदापार तरंग संगत तनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्यमां रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चन सायं सन्ततमेव शान्तहृदयः सायं वदो संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्ञाज्जान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुंभे पाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते संसारार्णवमज्जनेरनुदिनं तिष्ठन्ति बम्बारवेः लोकेशाङ्करसङ्गतिः खलु सदा सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमस्कृत सत्सङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवः धारः सुराराधितः तदपादाम्बुजपूजनेन भगवन् फालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम् किं तः सायमुमा सहाय चरणा भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं भूर्भगोः न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तदवन्नान्य विशेष कारणीयमे माचारः सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि चक्रं विद्यावरघटगदादर्पणं पद्मयुग्मं दोर्भिर्बिभ्रतसुरुचिरतनुं मेघविद्युन्निभाभम् गाढोत्कण्ठं विवशमनिशं पुण्डरीकाक्षलक्ष्म्योः एकीभूतं वपुरवतुवः पीतकौशेयकान्तं शङ्खचक्रगदापद्म कुम्भादर्शाब्जपुस्तकं बिभ्रतं मेघचपल वर्णं लक्ष्मीहरिं भजे विद्युतप्रभाश्लिष्टघनोपमानौ शुद्धाशये बिम्बितसुप्रकाशौ चित्ते चिदाभौ कलयामि लक्ष्मी नारायणौ सत्त्वगुणप्रधानौ लोको भवस्थे मलयेश्वराभ्याम् शोको रुदीन स्थितिनाशकाभ्यां नित्यं युवाभ्यां
न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां संपत् सुखानंद विधायकाभ्यां भक्तावनाना रत दीक्षिताभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दृष्टोपकारे गुरुतां च पञ्च विंशावतारान् सरसं ददद्भ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां क्षीराम्बुराश्या दिविराड्भवाभ्यां नारं सदा पालयितुं पराभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां दारिद्र्यदुःख स्थितिदारिकाभ्यां दययैव दूरी कृतदुर्गतिभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां भक्तव्रजाघो घविदारकाभ्यां स्वीयाशयोद्भू तरजस्तमोभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्यां रक्तोत्पलाभा भवपुर्धराभ्यां पदमारिशङ्खा जगदाधराभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् अङ्घ्रिद्वयाभ्यश्चकल्पकाभ्यां मोक्षप्रदप्राक्तनदम्पतिभ्यां नित्यं युवाभ्यां न तिरस्तु लक्ष्मी नारायणाभ्यां जगतः पितृभ्याम् इदं तु यः पठेत् स्तोत्रं लक्ष्मीनारायणाष्टकम् एहि कामुस्मिकसुखं भुक्त्वा स लभते मृतम् श्रीप्रदोषपूजास्तोत्रम् ब्रह्मा शिवार्चन विधिं विधिभिर्विदित्वा भक्त्या प्रदोषसमये शिवपूजनेन पूज्यो भवत्यनुदिनं प्रणवान्वितानि पञ्चाक्षराणि शिवनाम मनोहराणि वाणी च वाग्भिरमिताभिरभङ्गुरार्थे प्रस्तौति शङ्करपदाम्बुजपूजनं च कृत्वा प्रदोषसमयेष्वमराङ्गनाभिः साकं प्रनृत्यति विभूतिपवित्रगात्रा देवास्तावदुमासहाय चरणाम्भोजं प्रदोषे मुहुर्बिल्वाद्यः कुसुमेश्च चन्दनवरः सम्पूज्य जातोत्सवाः तत्पूजा विरताः कदापि न भवन्त्येवामृता स्वादने को वा स्याद्विरतः प्रमोदविरतः को वा जगन्मण्डले कः प्राणी गणनाथ नाथ चरणाम्भोजार्चनानादरः सायंकालमवाप्य दुर्लभतरं ब्रह्माण्यमासाद्य च
त्यक्त्वा केवलमन्त्यजानपि महापापाश्रयान् दुर्मुखान् दुर्वीर्यान् दुरदृष्टकोटिघटितान् जारोपजारोद्भवान् मन्येमुं पुरुषाधमं नरखरं दुरवीर्यतापोद्भवम् पापिष्ठातिवरिष्ठमयकपकुल स्त्रियो निगन्धोन्मुखम् यः सायं शिवलिङ्गसङ्गरहितः कार्यान्तरव्यापृतः शृङ्गाराधनसाधनादिविमुखो भूभाररूपः परम् तदवंशः प्रलयं प्रयाति सहसा तन्नाशकैस्तैर्विना ब्रह्माण्ड प्रलये प्रदोष समये यः शङ्करानार्चकः तच्चित्तं खलु पित्तपीतमनिशं तातोऽपि तस्याधमः तन्माता व्यभिचारिणी शुनकजा जातापि सारासभेः ब्रह्माण्डानि पुनाति शङ्करपरः सायं शिवाराधकः तत्तातः सुकृती सती च जननी तत्सोदरो ब्राह्मणः तत्सन्तानसमृद्धिरप्यनुदिनं तस्याभिवृद्धिः सदा सन्तोषैर्धनधान्यदारविरविद वाद्यव्युच्चयः सन्ततम् तदपादाब्जरजः परं शिरसि मे तस्मै नमः सर्वदा यः सायं शिवलिङ्गपूजनतः श्रान्तः प्रणामैर्मुहुः नृत्योत्साहकरः कराद्यभिनयः अत्यादरादादर व्याहरेर्हर शङ्कर स्मरहर त्राहीत्यमन्दोत्सवः सङ्गस्तेन ममास्तु सन्ततमुमाकान्तं प्रदोषेषु यः क्षीराद्यैरभिषिच्य लिङ्गविलयं श्रीचन्दनालेपनेः बिल्वैरप्यमलेरमन्दविलसद्गन्धैर्मन्दान्वितेः कुन्दैरर्चयति प्रकृष्टविभवः कर्पूरदीपादिभिः सत्सङ्गे दीपपायनं भवतु मे यः सायमीशार्चनम् ध्यात्वानन्दघनो विभूतिकवचो रुद्राक्षभूषोत्सवः जिह्वा शङ्करनामरूपसुसुधा पुरादिदारस्वादन व्यासक्ता शिवलिङ्गपूजनमहोत्साहस्य सायं मुहुः वासः स्यान्मम तस्य मन्दिरवरे यः सायमीशार्चना नन्दापारतरङ्गसङ्गततनुर्भूतिप्रभाभूषितः रुद्राक्षाभरणः प्रतिक्षणमपि श्रीमन्विरूपाक्ष्यमाम् रक्ष्यं प्रेक्ष्य परीक्ष्य मामकधिया रक्षेति यः संवसेत् पातालेऽप्युरगेश्वर प्रभृतयः श्रीहाटकेशार्चन सायं सन्ततमेव शान्तहृदयः सायं वधू संयुताः धूपैर्दीपगणैश्च चन्दनवरैः पुष्पैर्मन्दैरपि प्राज्याज्जान्नवरैरपारमधुरैर्नाट्यादिभिश्चान्वहम् सायंकाल शिवार्चनस्य महिमा केनापि न ज्ञायते तस्मादेव विमोहमेत्य बहवः त्यक्त्वा शिवाराधनम् कुम्भे पाकमुपेत्य गर्भजनितक्लेशं च सम्प्राप्यते संसारार्णवमज्जनेरनुदिनं तिष्ठन्ति बम्बारवेः लोके शाङ्करसङ्गतिः खलु सदा
सायं शिवाराधना ध्यानाय प्रभवत्यवश्यमस्कृत सत्सङ्गतेस्तत्फलम् सायस्यास्ति स एव भाग्यनिवः भारः सुराराधितः तदपादाम्बुजपूजनेन भगवन् फालेक्षणस्तुष्यति आकल्पं यदि धर्मकोटिभिरहो रात्रं च यो नीयताम् किं तः सायमुमा सहाय चरणा भोजार्चनं चेद्भवेत् पातिव्रत्य समं खलु व्रतमिदं त्यागेस्य किं भुर्भगोः न स्यादेव ततः कदापि न परित्याज्यं शिवाराधनम् सायंकाल शिवार्चनेन भगवान् तुष्टो यथा शंकरः तद्वन्नान्य विशेष कारणीयमे माचारः सतुष्यत्यपि तस्मात् सायमुमा सहाय भजनं कृत्वा विमुक्तो भवेत् पापापारमहाम्बुराशिभिरपि प्राप्नोति भाग्यान्यपि।